प्रवासी स्वस्तिवान् व्रजेत् स्त्रियो राजस्वला शुद्ध्वा पुत्रान् स्यूरवृद्धमान् पूजयन् स पठेत् समे मितिघासं पुरातनं सर्वभावै प्रमुच्येद दीर्घमायुराप्नुयात् प्रणम्य शिरसा निध्यं श्रोतव्यं क्षत्रियै विजयेत् ऐश्वर्यं पुत्रलाभस्य भविष्यति न संशयः रामायणमितं कृष्णं शृण्वतः पठतः सताः प्रीत्यते सततं राम सखि विष्णुः सनातनः आदिदेवो महाबाहो हरिर्नारायण प्रभुः साक्षान् रामो रघुश्रेष्ठ शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियस्समुख्या सुखमुत्थं सद्वा शुभं काव्यमितं महार्तं प्राप्नोति सर्वा भुविसार्थसिद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियस्समुख्या सुखमुत्थमं च सद्वा शुभं काव्यमितं महार्तं प्राप्नोति सर्वा भुविसार्थसिद्धिम् आयुष्यमारोग्यकरं सत्यं सौरात्रिकं भुक्तिकरं शुभं च शोधव्या शोधव्यमेतन्यमेन सद्भिर् आज्ञानमोजघ्रं प्रतिगामये एवमेतत् पुरा वृत्तमाज्ञानं पत्रमस्तुवः प्रख्यातकरतद्वित्रं विप्रस्तमं बलं विष्णो प्रवर्ततां देवाः सर्वे दुष्यन्ति ग्रहणाः श्रवणात्तताः रावणस्य श्रवणात् दुष्यन्ति पितरस्तताः भक्त्या रामस्य ते सेवान् संहतीतां ऋषिणां कृतां लेखयन्ती तेषां वाचरिष्ठे विष्टवेः भक्त्या रामस्य ये सेवां संहतीता संमहीतां ऋषिणा कृतां लेखयन्ती च नरस्तेषां वासस्त्री विष्टवेः इत्याशेषे भद्रामाल्ये वाल्मीकादिकाव्ये युक्तकाण्डे 1 त्रिशतन्तकः पट्टाभिषेक सर्गः सम्पूर्णम्